જય શ્રી સ્વામિનારાયણ। આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ। આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપનું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ। તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાયેલ શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપી। હરિ ઓમ સહસ્ર શીર્ષા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકૌ સર્વત્ય સપ્રતપાત્ય તિષ્ઠદશાંગુલમ પુરુષ એવેદકૌ સર્વં જદભૂतं જશ્ચ ભાવ્યમ ઉતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમાતો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃतं દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખં વ્યક્રામત્સાશનાનશને અભિ તતો વિરાડ જાયત વિરાજો અધિપુરુષઃ સજાતો અત્યરિષ્ટત પશ્ચાદ ભૂમિમતો પુરઃ તસ્માદ્ ધગ્યાત સર્વહૂતઃ સંભૃતં પ્રિખદાજ્યમ પશુંસ્તાશ્ચક્રે વાયવ્યાનારણ્ય ગ્રામ મયા કૃષ્ણેન નિહતાઃ સાર્જુનેન રણેષુ યે પ્રવર્તયિષાન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવા તદા ભક્તાદ અહં નારાયણો મુનિઃ જનિષે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપાન્દ્રતાં પ્રાપ્તા દૃશિંસ્તાત તથોદ્ધવમ તતો વીતાસુરેભ્યોऽહં સદ્ધર્માં સ્થાપયન્ન જ સદ્ધર્માં સ્થાપયન્ન જ। બોલો સ્વામિનારાયણ ભગવાનની જય, શ્રી હરિકૃષ્ણ મહારાજની જય, શ્રી રાધારમણ દેવની જય, શ્રી લક્ષ્મીનારાયણ દેવની જય, શ્રી નરનારાયણ દેવની જય, શ્રી ગોપીનાથજી મહારાજની જય, શ્રી મદન મોહનજી મહારાજની જય, શ્રી કષ્ટભંજન દેવની જય। अथ तृतीय प्रकरणे त्रयस्त्रिंशोऽध्यायः जना ऊचुः स्वामिनारायणाय स्वाहा एकादशी व्रतमिदं विधिनाकेन सत्पते अस्माभिरिह कर्तव्यं वक्तुर्मर्हसि तद्धिनः स्वामिनारायणाय स्वाहा। श्री नारायण मुनिर्वाच स्वामिनारायणाय स्वाहा एकादशी व्रतविधिं स्मृतिवाक्यैः सनिर्णयं मदाश्रितेभ्यो वक्ष्यामि स्निग्धेभ्यो वोहमादरात् स्वामिनारायणाय स्वाहा। उदयात् प्राक् च तस्तस्त्रु घटिका अरुणोदयः फलमात्रमपि त्याज्यं दशम्यास्तत्र सर्वथा स्वामिनारायणाय स्वाहा। शुद्धा विद्धा द्वयीनन्दा त्रेधा न्यूनसमाधिकैः षट्प्रकाराः पुनस्त्रेधा द्वादश्यूनसमाधिकैः स्वामिनारायणाय स्वाहा। एवमष्टादश
विधा प्रोक्तां पूर्वैर्महर्षिभिः विद्धायास्तत्र हेयत्वात् शुद्धायां किञ्चिदुच्यते स्वामिनारायणाय स्वाहा आदित्योदय वेलायाः प्राङ्मुहूर्तद्वयान्विता एकादशी तु सम्पूर्णा शुद्धा च परिकीर्तिता स्वामिनारायणाय स्वाहा एकादशी द्वादशी वा धीका चेत्यत्यजां दिनं पूर्वं ग्राह्यं तत्तुरं स्याद् इति वैष्णवनिर्णयः स्वामिनारायणाय स्वाहा एकादशी यदा लुप्ता परतो द्वादशी भवेत् उपोष्या द्वादशी तत्र यदीच्छेत् परमां गतिं स्वामिनारायणाय स्वाहा दशमी मिश्रिता पूर्वा द्वादशी यदि लुप्यते उपोषा द्वादशी तत्र त्रयोदश्यां तु पारणं स्वामिनारायणाय स्वाहा सम्पूर्णेकादशी त्याज्य परतो द्वादशी यदि उपोष्या द्वादशी तत्र द्वादश्यामेव पारणं स्वामिनारायणाय स्वाहा नवमी फलमेकं स्यात् दशमी परतो यदि उपोष्या द्वादशी शुद्धा त्रयोदश्यां तु पारणं स्वामिनारायणाय स्वाहा अविद्धेकादशी स्याच्च द्वादशी वृद्धिगामिनी यदा तदोपवासस्तु शक्तेः कार्यदिनद्वये स्वामिनारायणाय स्वाहा द्वादश्यामेव चाशक्तिर्विष्णुभक्तेर्रुपोषणं कर्तव्यं सोत्सवं भक्त्या द्वादश्यामेव पारणं स्वामिनारायणाय स्वाहा एकादशीमुपोष्याथ द्वादशीं समुपोषयेत् न तत्र विधिलोपः स्याद्देवो यदुभयोर्हरिः स्वामिनारायणाय स्वाहा दशमी पञ्चपञ्चाशत् घटिका यावदेव हि तावन्न दशमी वेदः प्रोक्तस्तदूर्ध्वतः स्वामिनारायणाय स्वाहा एवमेव हि गोस्वामी विठ्ठलेशमतं ततः मदीयैरपि युष्माभिस्तदेव ग्राह्यमादरात् स्वामिनारायणाय स्वाहा बहुवाक्यविरोधेऽथ सन्देहे च तिथेर्विदाम् उपोष्या द्वादशी शुद्धा त्रयोदश्यां तु पारणं स्वामिनारायणाय स्वाहा एकादशी प्रमादेन विस्मृता स्याद्यदा तदा परेह्नि द्वादशीमेव समुपोष्य व्रतं चरेत् स्वामिनारायणाय स्वाहा एकादशेन्द्रियाणां यत्तत्तद्विषयलक्षणं हित्वाहारं वासुदेव सम्मुखत्वम् अखण्डितं स्वामिनारायणाय स्वाहा एकादशी व्रतस्यैतन्मुख्यं भवति लक्षणम् उपवासो निराहार एष एव मतो बुधैः स्वामिनारायणाय स्वाहा उपावृतस्य पापेभ्यो यस्तु वासो गुणैः सह उपवासः स विज्ञेयः सर्वभोगविवर्जितः स्वामिनारायणाय स्वाहा तज्जप्यजपनं ध्यानं तत्कथाश्रवणादयः उपवासकृता मेते गुणः प्रोक्ता मुनीषिभिः स्वामिनारायणाय स्वाहा क्षमा सत्यं दया शौचं दानमिन्द्रियनिग्रहः देवपूजाग्निहवनं सन्तोषः स्तेयवर्जनं स्वामिनारायणाय स्वाहा एकादशं ब्रह्मचर्यम् अहिंसा रसवर्जनं सर्वव्रतेषु सामान्या धर्म एते त्रयोदश स्वामिनारायणाय स्वाहा स्मृतिश्चालोकनं गन्धः स्वादनं चापि कीर्तनम् अन्नस्य सर्वथा वर्जम् उपवासं प्रकुर्वता स्वामिनारायणाय स्वाहा पतितान् नास्तिकान् हिंस्रान् अन्त्यजान् वेदनिन्दकान् नाभिभाषेत नेक्षेत न स्पृशेत व्रती नरः स्वामिनारायणाय स्वाहा अनातुरो सकुर्नेव पीबेतोऽयं व्रती क्वचित् इन्द्रियक्षोभजननं भक्षयेन्न न किञ्चन स्वामिनारायणाय स्वाहा गात्राभ्यङ्गं शिरोभ्यङ्गं ताम्बूलं चानुलेपनं व्रतस्थो वर्जयेदेव खट्वायां शयनं तथा स्वामिनारायणाय स्वाहा स्त्रीणां सम्प्रेक्षणात् स्पर्शात् ताभिः सङ्कथनादपि विपद्यते ब्रह्मचर्य स्वदारेषु तु सङ्गमात् स्वामिनारायणाय स्वाहा प्राप्त आवश्यके कार्ये भाषणे तु परस्त्रिया स्पर्शे वापदि संवृत्ते न दोषो गृहिणां स्मृतः स्वामिनारायणाय स्वाहा असकृज्जलपानाच्च सकृत्ताम्बूलवच्च वर्णात् उपवासः प्रणश्वेदे दीवास्वापाच्च मैथुनात् स्वामिनारायणाय स्वाहा अश्रुप्रपातो रोषश्च कलहस्य कृतिस्तथा पुरुषं च स्त्रियं सद्यो व्रतात् भ्रंशयति ध्रुवं स्वामिनारायणाय स्वाहा दानं व्रतं च नियमा ज्ञानं ध्यानं हुतं जपः यत्नेनापि कृतं सर्वं क्रोधिस्तस्य वृथा भवेत्
भवेत् स्वामिनारायणाय स्वाहा मिथ्यावादे दिवा स्वापे बहुशोऽम्बुनिषेवणे अष्टाक्षरं व्रती जप्त्वा शुध्यत् अष्टोत्तरं शतं स्वामिनारायणाय स्वाहा तेन नास्तिक हिंसादि भाषणादो व्रती पुमान् अष्टाक्षरं जपेत् स्नात्वा शतत्रयमुदङ्गमुखः स्वामिनारायणाय स्वाहा ताम्बूलमद्य मांसादि भक्षणे मैथुने तथा ग्राम्यवार्ता प्रकथने गालिदाने च ताडने स्वामिनारायणाय स्वाहा तमालभक्षे मदकृद्भक्षे च द्युतिदेवने अज्ञानादपि सञ्जाते व्रतलोपो भवेत् ध्रुवं स्वामिनारायणाय स्वाहा विभर्तृकायाः स्पर्शस्तु भवेत् पुंसो धिया यदा तस्याः पुंसोऽथ च स्पर्शो व्रतलोपस्तदोभयोः स्वामिनारायणाय स्वाहा बुद्धिपूर्वं वीर्यपातः पुंसः स्वप्नोऽपि चेद् भवेत् तदापि व्रतलोपः स्यात् तत्पुमान् बिभयात् स्त्रियः स्वामिनारायणाय स्वाहा अष्टावेवाव्रतघ्नानि जलं मूलं फलं पयः हविर्ब्राह्मणकाम्या च गुरोर्वचनमौषधं स्वामिनारायणाय स्वाहा सर्वभूतभयेनाथ व्याधिनाज्ञातनोऽपि वा व्रतभङ्गो यदि भवेत् तर्हि दोषो न विद्यते स्वामिनारायणाय स्वाहा पूर्वं व्रतगृहीत्वा यो नाचरेत् काममोहतः जीवन् भवति चाण्डालो मृतः श्वा च स जायते स्वामिनारायणाय स्वाहा क्रोधात् प्रमादाल्लोभाद्वा व्रतभङ्गो भवेद्यदि दीनत्रयं न भुञ्जीत मुण्डनं शिरसोऽथवा स्वामिनारायणाय स्वाहा जाता शौचे मृता शौचे व्रतप्रारम्भतः पुरा प्राप्ते नित्यं व्रतं कुर्याद्दानार्चादिविवर्जितं स्वामिनारायणाय स्वाहा उपवासंश्च नियमान् पालयन् सुतकी स्वयं व्रताङ्गदेव पूजादि कार्यद् ब्राह्मणेन वै स्वामिनारायणाय स्वाहा प्रारब्धेऽथ व्रते प्राप्ते सूतके च व्रती स्वयं स्नात्वा व्रताङ्गदेवस्य भक्त्या कुर्वीत पूजनं स्वामिनारायणाय स्वाहा नारीरजो दर्शने तु कृत्वा स्वयमुपोषणं देवार्चनादि चान्येन कारयेत् प्रयता व्रते स्वामिनारायणाय स्वाहा व्रतोपवास दिवसे श्राद्ध प्राप्तौ तु पुरुषः पितृमन्नमुपाघ्राय कुर्वीत व्रतमादरात् स्वामिनारायणाय स्वाहा वैष्णवेस्तु विशेषेण श्राद्धमेकादशी भवं द्वादश्यामेव कर्तव्यं पीतरो वैष्णवा यतः स्वामिनारायणाय स्वाहा गर्भिणी रोगिणी च स्त्री सूतिका चापदङ्गता अन्यनेव व्रतं स्वीयं कारयन्न तु हापयेत् स्वामिनारायणाय स्वाहा भार्यापत्युर्व्रतं कुर्यात् भार्ययाश्च प्रतिव्रतं तद्भावे परस्ताभ्यां व्रते प्रतिनिधिर्मतः स्वामिनारायणाय स्वाहा पुत्रं शिष्यं विनीतं वा भगिनीं भ्रातरं च वा येषामभावे विप्रं वा व्रते स्वस्य नियोजयेत् स्वामिनारायणाय स्वाहा पितृमातृपतिर्भ्रातृर्गुर्वेथ च विशेषतः य कुर्यादुपवासं स पुण्यं शतगुणं व्रजेत् स्वामिनारायणाय स्वाहा उपवासासमर्थो वा विप्रमेकं सुभोजयेत् तावद्धनं च वा दद्यात् भुक्तस्य द्विगुणं पुमान् स्वामिनारायणाय स्वाहा सहस्रसंहितां देवीं जपेद्वा प्राणसंयमान् कुर्याद्वादश संख्याकान् यथाशक्त्या तुरो नरः स्वामिनारायणाय स्वाहा शारीरान् नियमान् स्तोत्र कर्ता कारयिता तथा पालयेत् सकलान् भक्त्या श्रम एवान्यथा भवेत् स्वामिनारायणाय स्वाहा कास्यं माशान् मसुरांश्च चर्णकान् कोदत् दूषकान् शाकं मधुपरान्न च पुनर्भोजन मैथुने स्वामिनारायणाय स्वाहा द्यूतमत्यम्बुपानं च मृषावादं तथा कलिं गन्धताम्बूलपुष्पादि दशम्यां वैष्णवस्त्यजेत् स्वामिनारायणाय स्वाहा अत्याहारम सत्संगम नृतं च दिवा स्वपिं त्यजेत् स्वपेन्निशि भुवि शब्दादिविषयोज्जितः स्वामिनारायणाय स्वाहा दिवादशम्यां लघुभुक् स्नात्वाभ्यर्च्य हरिं निशि उदङ्मुखो व्रतस्यास्य गृह्णीयान्नियमं नरः स्वामिनारायणाय स्वाहा एकादश्यां तु वा प्रातर्दन्तधावनपूर्वकं स्नातोपवासनियमं गृह्णीयात् सन्निधो हरेः स्वामिनारायणाय स्वाहा एकादश्यां निराहारः स्थित्वा हमपरे हनि भोक्ष्यामि पुण्डरीका
पुण्डरीकाक्ष शरणं मे भवाच्युत स्वामिनारायणाय स्वाहा रजन्यान्ति मे यामे समुत्थाय हरिं हृदि ध्यात्वा प्रणम्य भक्तांश्च कुर्याच्छोषविधिं पुमान् स्वामिनारायणाय स्वाहा नदन्तधावनं कार्यं काष्ठनैकादशी दिने अपां द्वादशगण्डूषैः पर्णाद्यैः शोधयेन्मुखं स्वामिनारायणाय स्वाहा स्नात्वां सम्नेत्यकं कर्म विधाय स समाहितः शक्त्या संवृत्तसंभारः कुर्यात् कृष्णमहार्चनं स्वामिनारायणाय स्वाहा व्रतकर्ता पुमानर्चेद् एकादश्यधिपैः सह सशक्तिभिश्च श्रीकृष्णं रुक्मिणीकान्तमादरा स्वामिनारायणाय स्वाहा एकादशी स्वामिनाम्ना कृष्णं वेकं समर्चयेत् तच्छक्तिनाम्ना लक्ष्मी च भक्त्या शक्तस्तु पुरुषः स्वामिनारायणाय स्वाहा मार्गशीर्षे शुक्लपक्षे मोक्षदेकादशी मता पूजनीयश्च मालत्या केशवोत्र श्रिया सह स्वामिनारायणाय स्वाहा अर्ध्ये फलं तु नारङ्गीं नैवेद्ये मोदकास्तथा सप्तधान्यानि देयानि मुख्यान्यत्रोदितानि वै स्वामिनारायणाय स्वाहा मार्गशीर्षे कृष्णपक्षे सफलैकादशी मता संकर्षणोत्र सम्पूज्यः सुनन्दा सहितः प्रभुः स्वामिनारायणाय स्वाहा पूजायां मुनिपुष्पाणि नैवेद्ये गुडकामतः अर्ध्याध्रे चामृतफलं स्वर्णदानं च कथ्यते स्वामिनारायणाय स्वाहा पौषे शुक्ला तु सानन्दा कथितैकादशी तिथिः नारायणोत्र सम्पूज्यः पद्मया सह भक्तितः स्वामिनारायणाय स्वाहा कुम्भान्युक्तानि पुष्पेषु चूर्णं नैवेद्यमत्र च अर्ध्ये च दाडिमफलं देयं च धृतपात्रकं स्वामिनारायणाय स्वाहा एकादशी पौषकृष्ण तिलदाख्या च कीर्तिता तस्यां श्रीप्रियया साकं वासुदेवोर्च उच्यते स्वामिनारायणाय स्वाहा कल्हाराण्यत्र पुष्पाणि नैवेद्ये धृतपूरकः ज्ञेया द्राक्षाफलं चार्थे वस्त्रदानमिहोत्तमं स्वामिनारायणाय स्वाहा माघे शुक्लाझया नाम्नी कथितैकादशी तथा नित्या सह सम्पूज्यो माधवस्तत्र हीश्वरः स्वामिनारायणाय स्वाहा पुष्पेषु बुकुलान्यर्घे बीजपूरं निवेदने मण्डकाश्चात्र दाने च तिलद्रोणः प्रकीर्तितः स्वामिनारायणाय स्वाहा एकादशी माघकृष्णे विजयाख्याथ कथ्यते प्रद्युम्नो व्रतिभिस्तत्र पूजनीयो धिया सह स्वामिनारायणाय स्वाहा पूजायां तुलसी मुख्या तत्र जम्बीरमर्हणे सोहालिकाश्च नैवेद्ये दाने तूपान होमते स्वामिनारायणाय स्वाहा एकादशी फाल्गुने च शुक्ला धात्रीति कीर्त्यते गोविन्दं पूजयेत्तत्र चन्द्रवत्या सह व्रती स्वामिनारायणाय स्वाहा मन्दाराण्यत्र पुष्पेषु कंसारश्च निवेदने तिलपात्रं तथा दाने ज्ञेयमक्षोडमर्हणे स्वामिनारायणाय स्वाहा एकादशी फाल्गुने च कृष्णोक्ता पापमोचनी अनिरुद्धः पूजनीयः सुशीला सहितस्त्विह स्वामिनारायणाय स्वाहा कुन्दपुष्पाणि पूजायां सेवाक्षोक्ता निवेदने कर्कन्दुफलमर्ध्यत्र दाने च तिलगोर्मता स्वामिनारायणाय स्वाहा एकादशी चैत्रशुक्ले विमलाख्या प्रकीर्तिता कामदाख्या च सैवोक्ता सर्ववाञ्छितदायिनी स्वामिनारायणाय स्वाहा रमया सहितः शक्त्या तत्र विष्णुस्तु पूज्यते उपचारैः षोडभिर्यथा विन्तं यथाविधि स्वामिनारायणाय स्वाहा अर्घ्ये फलं चिर्भटाख्यम् आम्रपुष्पं च पूजने नैवेद्यस्तक्तवश्चात्र दाने पक्वान् मीरितं स्वामिनारायणाय स्वाहा एकादशी कृष्णपक्षे चैत्रे प्रोक्ता वरूथिनी नन्दाया सहितः शक्त्या तत्रार्च पुरुषोत्तमः स्वामिनारायणाय स्वाहा अर्घ्ये जातिफलं प्रोक्तं नैवेद्ये वटकास्तथा चम्पकानि च पुष्पेषु तत्र दाने च भूर्मता स्वामिनारायणाय स्वाहा एकादशी मोहिनी च वैशाख्यस्य सितोदिता माधव्याः स सम्पूज्यस्तस्यां तो मधुसूदनः स्वामिनारायणाय स्वाहा पुष्पेषु मल्लिकात्रोक्ता नैवेद्ये पायसं तथा अर्घ्ये फलं च पनसं शय्यादानं च कीर्त्यते स्वामिनारायणाय स्वाहा एकादशी त्वपराख्या वैशाख्यस्यासिता मता कैतकैः पूजनीयोऽत्र सहत्रय्या यथोक्षजः स्वामिनारायणाय स्वाहा अर्घ्ये बहुफलं प्रोक्तं दुग्धोदननिवेदनं सवत्सायाश्च गोर्दानं ब्राह्मणायोदितं त्विह स्वामिनारायणाय स्वाहा एकादशी निर्जलाख्या ज्येष्ठ शुक्ले प्रकीर्तिता
पद्माक्षा सह सम्पूज्य स्त्रीविक्रम इह प्रभुः स्वामिनारायणाय स्वाहा पुष्पेषु यूथिका मुख्या अर्घ्ये ताम्रफलं मतं नैवेद्ये दधिभक्तं च दाने छत्रं प्रकीर्त्यते स्वामिनारायणाय स्वाहा एकादशी ज्येष्ठ कृष्णा योगिनी संज्ञिकामता क्षेमङ्कर्या सहस्रार्चो नृसिंहाह्वय ईश्वरः स्वामिनारायणाय स्वाहा भृङ्गराजोत्र पुष्पेषु ज्ञेयोर्घ्ये जाम्बवं फलं नैवेद्ये पिण्डकाः प्रोक्ता दानं च जलगोर्मतं स्वामिनारायणाय स्वाहा आषाढे शुक्लपक्षेथ शयन्येकादशी मता वामनः कमलायुक्तः पूजनीयोऽत्र भक्तितः स्वामिनारायणाय स्वाहा अपामार्गोत्र पुष्पेषु नैवेद्ये पूरिकास्तथा नालिकेरिफलं त्वर्घ्ये दानं च स्वर्णगोर्मतं स्वामिनारायणाय स्वाहा आषाढ कृष्ण पक्षे च कामिकेकादशी मता अच्युतो विजयायुक्तः सम्पूज्यस्तत्र भक्तितः स्वामिनारायणाय स्वाहा पुष्पेषु पारिजातानि बिल्वमर्घ्ये फलं मतं शतच्छिद्रं च नैवेद्ये दानं स्त्रीपुंसवस्त्रयोः स्वामिनारायणाय स्वाहा एकादशी पुत्रदाख्या श्रावणस्य सितामता श्रीधरः पूजनीयोऽत्र कान्तिमत्या सहैव च स्वामिनारायणाय स्वाहा शतपत्राणि पुष्पेषु नैवेद्ये पूपकास्त्विह प्रोक्तः सीताफलं चार्घ्ये पादुकादानमुत्तमं स्वामिनारायणाय स्वाहा अजाख्या श्रावणे मासि कृष्णेकादशुदीरिता सुन्दर्या च सहैवार्चस्तस्यां देवो जनार्दनः स्वामिनारायणाय स्वाहा पुष्पेषु पाटला मुख्या अर्घ्ये पूगिफलं मतं दाने च महिषी प्रोक्ता नैवेद्ये गुडमोदकाः स्वामिनारायणाय स्वाहा एकादशी भाद्रपदे शुक्ला पद्माभिधामता यशिकेशोऽत्र सम्पूज्यो ह्यपराजितया सह स्वामिनारायणाय स्वाहा काशपुष्पाणि पूजायां तिलपिष्टं निवेदने कुष्माण्डमर्घ्ये विज्ञेयं दाने ब्रह्मपुरी मता स्वामिनारायणाय स्वाहा एकादशी भाद्रपदे कृष्णा च कथितेन्दिरा उपेन्द्रः सुभगायुक्तं पूज्यो दूर्वाभिरत्र तु स्वामिनारायणाय स्वाहा अर्घ्ये शिवाफलं प्रोक्तं कर्णवेष्टं निवेदने कन्यादानं तथा त्रोक्तं व्रतसाङ्गफलाप्तये स्वामिनारायणाय स्वाहा एकादश्याश्चिने मासि शुक्ला पाशाङ्कुशाभिधा पद्मनाभः पद्मवत्या सह पूज्योऽत्र भक्तितः स्वामिनारायणाय स्वाहा शमीपत्राणि पूजायाम् अर्घ्ये कामफलं मतं शालिपिष्टं च नैवेद्ये दाने प्रोक्तास्तमोदकाः स्वामिनारायणाय स्वाहा आश्विने कृष्णपक्षे तु रमाख्येकादशी मता हिरण्यया सहाभ्यर्चो हरिस्तस्यामधीश्वरः स्वामिनारायणाय स्वाहा पुष्पेषु मुचुकुन्दानि तत्रार्घ्ये कदलं मतं नैवेद्ये च तत्साध्यं दानं घृतघटस्य च स्वामिनारायणाय स्वाहा कार्तिके शुक्लपक्षे तु बोधन्येकादशी मता राधया स सम्पूज्यस्तत्र दामोदरः प्रभुः स्वामिनारायणाय स्वाहा पद्मपुष्पाणि पूजायां मुख्यान्यत्र निवेदने मुद्गचूर्णे पद्मफलम् अर्घ्ये देयस्तु मञ्चकः स्वामिनारायणाय स्वाहा कार्तिके कृष्णपक्षे स्यात् एकादश्य भयाभिधा कृष्णः सुलक्षणोपेतः पूजनीयोऽत्र च प्रभुः स्वामिनारायणाय स्वाहा तिलपुष्पाणि पूजायां नैवेद्ये च गुडौदनः ग्राह्यं सदा फलं चार्घ्ये तत्र देयो वृषो मतः स्वामिनारायणाय स्वाहा एकादश्यधिके मासि कमलाख्या च तत्पतिः पुरुषोत्तम इत्युक्तो विधिस्तन्मासिकोपरः स्वामिनारायणाय स्वाहा इत्येकादशिकाधीशा मया प्रोक्ता सशक्तिकाः तत्तत्पूजा विशेषश्च पूजकेप्सितपूरकः स्वामिनारायणाय स्वाहा औलाभे तुक्तवस्तूनां सर्वास्वेकादशीष्वपि कार्या पूजा यथाशक्ति यथा लब्धोपचारिके हि स्वामिनारायणाय स्वाहा फले पूगीफलं देयं पुष्पे च तुलसीदलं नैवेद्ये शर्कराखण्डो दाने चान्नं स्वशक्तितः स्वामिनारायणाय स्वाहा आनुकूल्ये सति पुमान् अनुकल्पं न कर्हिचित् गृहिण्याद्वित्तलोभेन प्रमादाप्याप्नुदादरात् स्वामिनारायणाय स्वाहा प्रतिमां कारितां शक्तिं
भक्त्या श्रीकृष्णस्य सहश्रियः हैम्यादिं पूजयेत् भक्त्या सर्वतो भद्रमण्डले स्वामिनारायणाय स्वाहा चतुर्विंशति संख्याक्यैः पूर्वोक्तैः केशवादिभिः नन्दादिभिः पार्षदैश्च तमर्चेत् सहस्रियं स्वामिनारायणाय स्वाहा असक्तस्त्वेकमभ्यर्चेत् तण्डुलाष्टदलाम्बुजे श्रीकृष्णं सश्रियं भक्त्या यथा लब्धोपचारकैः स्वामिनारायणाय स्वाहा एकादशधिपो यः स्यात् तन्नाम्ना कृष्णमर्चयेत् तस्य शक्तिर्भवेद्या च तन्नाम्ना रुक्मणीं तथा स्वामिनारायणाय स्वाहा एकादश्यधिपः सर्वे कृष्णस्यैकस्य पूजया पूजितास्युशक्तयश्च तेषां लक्ष्म्यास्तु पूजया स्वामिनारायणाय स्वाहा स्थापयित्वा व्रणं कुम्भं रत्नगर्भसकाञ्चनं वस्त्रेण वेष्टिते तस्मिन् स्थापयेत् पात्रमुत्तमं स्वामिनारायणाय स्वाहा कमलं द्वादशदलं कृत्वा तत्र सुशोभनं तत्राचेत् सश्रियं कृष्णं स्थापयित्वा यथाविधि स्वामिनारायणाय स्वाहा उपचारैः षोडशभिर्महापूजां समाचरेत् लघुपूजामशक्तस्तु भक्त्या कुर्वीत पुरुषः स्वामिनारायणाय स्वाहा सहैव वैदिकैर्मन्त्रैर्द्विजः पूजनमाचरेत् देशकालादिसङ्कीर्त्य मन्त्रानेतांश्च कीर्तयन् स्वामिनारायणाय स्वाहा तेजोमण्डलमध्यस्थं कोटिकन्दर्पसुन्दरं नवीननिरदश्यामं पीताम्बरधरं प्रभुं स्वामिनारायणाय स्वाहा दक्षेण पाणिना चक्रं शङ्खं वामेन बिभ्रतं रमया सेवितं वामे दिव्यपङ्कजहस्त्वया स्वामिनारायणाय स्वाहा अनेकदिव्यालङ्कारं वनमाला विभूषितम् उपास्यमानं प्रयत्ने हि पार्षदैर्गरुडादिभिः स्वामिनारायणाय स्वाहा स्तूयमानं मुनिगणैर्देवगन्धर्वकिन्नरैः कृष्णमेवं विधं ध्यात्वा ततः पूजनमाचरेत् स्वामिनारायणाय स्वाहा आवाहनीयं देवेशं भक्तानामभयप्रदं स्नुस्निग्धं वरदं शान्तं मनसा वाहयाम्यहं स्वामिनारायणाय स्वाहा सुवर्णमणिभिर्दिव्यैः खचिते देवनिर्मिते दिव्यसिंहासने स्निग्धे निषीद त्वं सुराधिपः स्वामिनारायणाय स्वाहा गङ्गोदकं सुरश्रेष्ठ सुवर्णकलशे स्थितं गन्धपुष्पाक्षतेर्युक्तं गृहाणरमया सह स्वामिनारायणाय स्वाहा गन्धपुष्पादिसंयुक्तं स्वर्णपात्रे स्थितं जलम् अर्घ्यं गृहाण भो देव भक्तानाभयप्रद स्वामिनारायणाय स्वाहा देवदेवं नमस्तुभ्यं पुराणपुरुषोत्तमं मया दत्तमिदं तोयं गृह्णीष्वाचमनीयकं स्वामिनारायणाय स्वाहा पयोदधिघृतं चैव मधुशर्करया युतं पञ्चामृतेन स्नपनं प्रीत्यर्थं प्रतिगृह्यतां स्वामिनारायणाय स्वाहा कामधेनुसमुद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुस्ते त्वयः स्नानार्थमर्पये स्वामिनारायणाय स्वाहा पयसस्तु समुद्भूतं यदम्लद्रव्ययोगतः दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यतां स्वामिनारायणाय स्वाहा नवनीतसमुत्पन्नं सर्वसन्तोषकारकं यज्ञागं देवताहारं धृतं स्नानार्थमर्पये स्वामिनारायणाय स्वाहा वृक्षसारसमुद्भूतं सर्वतेजविवर्धनं सर्वपुष्टिकरं देव मधुस्नानार्थमर्पये स्वामिनारायणाय स्वाहा इक्षुसारसमुद्भूतां शर्करां सुमनोहरां मलापहारिणीं स्नातुं गृहाणं त्वं मयार्पितं स्वामिनारायणाय स्वाहा नदीनां चैव सरसां मया नीतं जलं शुभं गृहाण स्नानमन्त्रेण प्रभो स्नायीमर्पितं स्वामिनारायणाय स्वाहा वस्त्रयुग्मं गृहाणत्वं पट्टसूत्रेण निर्मितं सूक्ष्मं कार्पसतन्तूनां सुवर्णेन विराजितं स्वामिनारायणाय स्वाहा नारायण नमस्तेऽस्तु पाहि मां भवसागरात् ब्रह्मसूत्रं सोत्तरीयं गृहाण पुरुषोत्तम स्वामिनारायणाय स्वाहा केयूरमुकुटश्चैव नूपुरेङ्गुल्यकैः पूजितोऽसि प्रयत्नेन रत्नाराभरणैर्विभौ स्वामिनारायणाय स्वाहा चन्दनं मलयोद्भूतं कस्तूर्यगुरुसंयुतं कर्पूणे च सम्मिश्रं स्वीकुरुष्वानुलेपनं स्वामिनारायणाय स्वाहा शतपत्रैः कर्णिकाश्चैर्चम्पकैर्मल्लिकादिभिः पुष्पैर्नानाविधिश्चैव पूजयामि सुरेश्वरः स्वामिनारायणाय स्वाहा
स्वाहा दशाङ्गसङ्गीतं धूपं सुगन्धं च मनोहरं गृहाण देवेश मया भक्त्या समर्पितं स्वामिनारायणाय स्वाहा आरार्त्रिकां सूरश्रेष्ठं वर्त्या गोधृतसिक्तया संयुक्ता तेजसा कृष्ण गृहाण सुरपूजित स्वामिनारायणाय स्वाहा अन्नं च पायसं भक्ष्यं सीतालेह्य समन्वितं दधि क्षीरघृतेर्युक्तं गृहाण सुरवल्लभ स्वामिनारायणाय स्वाहा नागवल्लिदलेर्युक्तं पुङ्गिफलसमन्वितं कपूरखदिरोपेतं ताम्बूलं प्रतिगृह्यतां स्वामिनारायणाय स्वाहा बीजपूराम्रपनस खर्जुरी कदलीफलं नारिकेरफलं दिव्यं गृहाण भगवन्निदं स्वामिनारायणाय स्वाहा न्यूनातिरिक्तपूजायाः सम्पूर्णफलहेतवे दक्षिणां कांश्चिनि देव स्थापयामि तवाग्रतः स्वामिनारायणाय स्वाहा नीराजनं गृहाणेश पञ्चवर्ति समन्वितं तेजोराशे मया दत्तं लोकानन्दकर प्रभो स्वामिनारायणाय स्वाहा जय देव जय मंगलदाता प्रभु जय मंगलदाता लक्ष्मीवर राधावर लक्ष्मीवर राधावर शरणागत पाता जय देव हर तू भारव मन्या जातो भुवि विष्णु ओम जातो भुवि विष्णु दीति जानकमनेकं दीति जानिकमनेकं जगनिथ सह विष्णुं भीष्मकतनया वरणे विधिसुरपति मुखेर ओम विधिसुरपति मुखे ऋषिभिक्तोऽधिपतिस्त्वं ऋषिभिक्तोऽधिपतिस्त्वं नरपतिगणमुखे जय देव जय मंगलमूर्ते ओम जय मंगलमूर्ते लक्ष्मीवर राधावर शरणागत पाता जय देव पार्थ प्रेमवशस्त्वं बहुधा पुरितेषाम् ॐ बहुधा पुरितेषां न्यवसो ननुभवसि त्वं जीवनमपि तेषां जय देव सौत्यं विधदद्विजयं प्रतिभटनृपसङ्घेर् ॐ प्रतिभटनृपसङ्घेर् दुर्जयमुज्झितशास्त्रो यकरोः सुरसङ्घै जय देव जय मंगलदाता ॐ जय मंगलदाता लक्ष्मीवर राधावर शरणागत पाता जय देव नूनं पाण्डवपत्न्या त्वयि कृत बहुदाने ओम त्वयि कृत बहुदाने प्रेमाकर्मण विद्या निदधे त्विति जाने निस्पृह मुक्तपतिस्त्वं विवशो हि वनादिम् ओम विवशो हि वनादिं ययिथयया स्मृतिमात्रो हित्वा कमलादिं जय देव जय मंगलदाता ओम जय मंगलदाता लक्ष्मीवर राधावर शरणागत पाता जय देव वात्स्यायन मुनिगीतं प्रथमं रसमखिलम् ॐ प्रथमं रसमखिलं गोपीषु च भमायां विदधित तं सफलं
जयदेव जयदेव साकं देवकलत्रेर्निजललना सङ्घैः ॐ निजललना सङ्घैः केलिं चामुधिवारिणि केलिं चामुधिवारिणि यदुसुरमुनिसङ्घैः जयदेव जयदेव जय मङ्गलदाता ॐ जय मङ्गलदाता लक्ष्मीवर राधावर लक्ष्मीवर राधावर शरणागत पाता जय देव जय देव संतृप्त रक्त किरीटं नवजलदशामम् ॐ नवजलदशामम् मकराभश्रुतिभूषण मकराभश्रुतिभूषणमीशस्मिततरामम् स्वर्णद्युति वसनं त्वां दधतं च नवीनं त्वां दधतं च नवीनं वन्दे हारिलकण्ठं दृशिमोदितदीनं जय देव जय देव जय मङ्गलदाता ॐ जय मङ्गलदाता लक्ष्मीवर राधावर शरणागत पाता जय देव स्वामिनारायणाय स्वाहा अंजलिस्थानि पुष्पाणि चार्पयामि जगत्पते गृहाण सुमुखो भूत्वा जगदानन्ददायक स्वामिनारायणाय स्वाहा नमस्ते देवदेवेश नमस्ते गरुडध्वज नमोस्तु विष्णवे तुभ्यं व्रतस्य फलदायक स्वामिनारायणाय स्वाहा पद्भ्यां कराभ्यां जानुभ्यामुरसा शिरसा दृशा वचसा मनसा चेति प्रणामोष्टांग ईरितः स्वामिनारायणाय स्वाहा बाहुभ्यां चैव जानुभ्यां शिरसा वचसा दृशा पञ्चाङ्गोय प्रणामः स्यात् पूजासु प्रविरामिमो स्वामिनारायणाय स्वाहा तत्राष्टांगः प्रणामस्तु पुंसामेव हितो मतः अन्यः पुंसां तथा स्त्रीणां सर्वेषामपि सम्मतः स्वामिनारायणाय स्वाहा प्रणमे दक्षिणे भागे किंश्चित् दूरे तु दण्डवत् कराभ्यां दक्षवामाभ्यां पादो गृह्णन् हरे क्रमात् स्वामिनारायणाय स्वाहा गोविन्द माधव दयालय दीनबन्धो श्रीमन्मनोनयन नन्दन दिव्यमूर्ते दिव्येन्द्रनीलमणिकान्ति मनोहराङ्ग श्रीरुक्मिणी रमण मामव वासुदेव स्वामिनारायणाय स्वाहा कंसादिदुष्टदमन प्रणितकबन्धो कामान्तकादिनुत शङ्खरथाङ्गपाणे श्रीद्वारिकापुरपुरन्दर पूर्णकाम श्रीरुक्मणीरमण मामम वासुदेव स्वामिनारायणाय स्वाहा आनन्दकन्द यदुनन्दन शारदीय पूर्णेन्दुबिम्बवदनाम्बुजमन्दहास भूभारराजबलना शनशेषबन्धो श्रीरुक्मिणी रमण मामव वासुदेव स्वामिनारायणाय स्वाहा भामानुरञ्जन समाह्यत पारिजात प्रद्युम्नतात पुरुहूत सभासदस्य पट्टाङ्गनाद्विगुणिताष्टसहस्रकान्तं श्रीरुक्मणीरमण मामव वासुदेव स्वामिनारायणाय स्वाहा आत्मीयपाण्डवहिते रतजिष्णुसूत कृष्णामनोभिलषितप्रदकल्पवृक्ष देवेन्द्रवन्द्य गरुडध्वज शार्ङ्गपाणे
श्रीरुक्मिणी रमण मामव वासुदेव स्वामिनारायणाय स्वाहा धर्माध्वसेतुरचनोद्यत नित्यदाने संतर्पित द्विजवरोग हरे मुरारे श्रीनारदादिमुनिगीत पवित्र कीर्ते श्रीरुक्मणि रमण मम वासुदेव स्वामिनारायणाय स्वाहा कारुण्यसागर भवाम्बुधिपारदायिन् कल्याणकृत् पतित पावन नामधेय ब्रह्मण्यदेव नरदेव शिखामणे त्वं श्रीरुक्मिणी रमण मामव वासुदेव स्वामिनारायणाय स्वाहा संसार खिन्न शरणागत जीव रक्षा नित्योद्यतोद्भव समर्पित नेज बुद्धि नानावतार परिपालित साधुलोकं श्रीरुक्मिणी रमण मम वासुदेव स्वामिनारायणाय स्वाहा अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष रमेश्वर स्वामिनारायणाय स्वाहा परमान्नमिदं दिव्यं कांस्यपात्रेण संयुतं वाणकं द्विजवर्याय सहीर्णयं ददाम्यहं स्वामिनारायणाय स्वाहा इति सम्पूज्य सम्प्रार्थ्य दिवाशेषं नयत्ततः श्रीमन्नारायण कथा कीर्तनश्रवणादिभिः स्वामिनारायणाय स्वाहा न व्यावहारिकं कर्म कार्यमेकादशी दिने औद्धवीयैर्नृभिः स्त्रीभिः किंश्चिदप्यापदं विना स्वामिनारायणाय स्वाहा कर्षुकैर्न कृषिः कार्या वणिग्भिः पणनं न च न क्रयो विक्रयश्चापि कार्यः कस्यापि वस्तुनः स्वामिनारायणाय स्वाहा स्त्रीभिः शोको रोदनं च न कार्यं सूत्रकर्तनं न वृथा भाषणं कार्यं न स्पृश्य स्पर्शनादि च स्वामिनारायणाय स्वाहा हर्यर्थमेव कर्तव्यम् इदं त्वेकादशी दिनं मदाश्रितैः कृष्णभक्तैः पुंभिस्त्रीभिश्च सर्वथा स्वामिनारायणाय स्वाहा परतन्त्रो भवेद्यस्तु दरिद्रो दुर्बलोऽथवा आवश्यकं हि कुर्वीत व्यवहारं न चाधिकं स्वामिनारायणाय स्वाहा दानं देयं यथा शक्ति द्विजाय प्रीतये प्रभोः रात्रौ जागरणं कार्यं भगवत्कीर्तनादिभिः स्वामिनारायणाय स्वाहा वैष्णवालयं जागरार्थं सन्मण्डलमथामिव गच्छतोस्तश्वमेघस्य फलं पुंसः पदे पदे स्वामिनारायणाय स्वाहा स्त्रीभिस्त्रिष्वेव कर्तव्यः पुंभिः पुंस्वेव जागरः कथादिभिर्हरेरेव न्यतोद्योदादिभिः क्वचित् स्वामिनारायणाय स्वाहा एकादशी दिने यस्तु भुञ्जितान्नं कुसङ्गतः चान्द्रायणेन शुद्धि स्यात् तस्य भुंसो न चान्यथा स्वामिनारायणाय स्वाहा एकभक्तेन नक्तेन तथैवायाचितेन च उपवासेन दानेन न निर्द्वादशिको भवे स्वामिनारायणाय स्वाहा नक्तं हविष्यान्नमोदनं वा फलं तिलाक्षीरमथाम्बुचाज्यं यत्पञ्चगव्यं यदि वापि वायुः प्रशस्तमत्रोत्तरमुत्तरं हि स्वामिनारायणाय स्वाहा प्रातः स्नात्वा पुनः पूजां नित्यनैमित्तिकार्चयोः कुर्यात् तत्र यथाप्तेन सदन्नेन निवेदनं स्वामिनारायणाय स्वाहा तन्त्रेण मूर्त्योरुभयोः समाप्य प्रातरर्चनं व्रतं निवेदयद् भक्त्या हरये स्वकृतं व्रती स्वामिनारायणाय स्वाहा अज्ञानतिमिरान्धस्य व्रते नानेन मे हरे प्रसीद सुमुखो भूत्वा ज्ञानदृष्टिप्रदो भव स्वामिनारायणाय स्वाहा कृष्णमूर्तिं ततो दद्यात् ब्राह्मणाय सदक्षिणां दानानि दद्याच्चान्यानि यथाशक्त्यन्नमेव वा स्वामिनारायणाय स्वाहा भोजयित्वा ततो विप्रान् शक्त्या साधुंश्च वैष्णवान् हविष्यानेन कुर्वीत पारणां प्रयतो व्रती स्वामिनारायणाय स्वाहा दिवा निद्रां परान्न च पुनर्भोजनमैथुने द्वादश्यां वर्जयेत्तेलं कांस्यपात्रे च भोजनं स्वामिनारायणाय स्वाहा पारणा हेतु लभ्येत स्वल्पापि द्वादशी
द्वादशी यदि तत्रैव पारणं कुर्यान्न ताम् उल्लङ्घयेद्व्रती स्वामिनारायणाय स्वाहा कलार्धं द्वादशीं दृष्ट्वा निशिदार्धूर्ध्वमेव हि अमाद्यानित्क्रियाः सर्वा कर्तव्याः स्तम्भुशासनात् स्वामिनारायणाय स्वाहा यदा भवेदति वाल्पा द्वादशी पारणादिने उषः काले द्वयं कार्यं प्रातर्मध्याह्नकर्म च स्वामिनारायणाय स्वाहा संकटे समनुप्राप्ते द्वादश्यां देवयोगतः अद्भिस्तु पारणां कुर्यात् पुनः भुक्तं न दोषकृत् स्वामिनारायणाय स्वाहा द्वादश्याः प्रथमः पादो हरिवासरसंगीतः तमतिक्रम्य कुर्वीत पारणं विष्णुतत्परः स्वामिनारायणाय स्वाहा आभाविकासित पक्षेषु मैत्रश्रवणरेवति संगमेनेव भोक्तव्यं द्वादशीर्हिरत् स्वामिनारायणाय स्वाहा मैत्राद्यपादे स्वपितिः विष्णुः श्रुतेश्च मध्ये परिवर्तमेति पोष्ण्यान्तपादे प्रतिबोधमेति सुप्तिर्प्रबोधपरिवर्तनमेव वर्ज्यं स्वामिनारायणाय स्वाहा एकादशि व्रतविधिस्तु मया यथावत् उक्तो जनः स्मृतिवचोन्वितवर्त्मनेत्थं सर्वैर्भवद्भिरयमादरतो विधेयो थोद्यापनं विधिवदस्य वदामि सम्यक् स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गी जीवने नारायणचरित्रे धर्मशास्त्रे तृतीयप्रकरणे प्रबोधन्युत्सवे एकादशी व्रतविधिनिरूपण नाम 33 स्वामिनारायणाय स्वाहा भुजय सद्गुरु स्वामी सहजानन्द दयाळु सहजानन्द दयाळु बलवन्त बहुनामी प्रभु जय सद्गुरु स्वामी चरण सरोज तमारा वंदु कर जोड़ी प्रभु वंदु कर जोड़ी चरणे शीश धराथी चरणे शीश धराथी दुख नाख्या तोड़ी प्रभु जय सद्गुरु स्वामी नारायण नर भ्राता द्विज कुल तनुधारी प्रभु द्विज कुल तनुधारी पामर पतित उधार्या पामर पतित उधार्या अगणित नर नारी प्रमलीला करताय विनाशी प्रभु करताय विनाशी 68 तीरथ चरणे 68 तीरथ चरणे कोटि गया काशी प्रभु जय सद्गुरु स्वामी पुरुषोत्तम प्रगटनु जे दर्शन करशे प्रभु जे दर्शन करशे काल कर्म थी छूटी काल कर्म थी छूटी कुटुंब सहित तरशे प्रभु जय सद्गुरु स्वामी आयवसर करुणा निधि करुणा बहु कीधी वाले करुणा बहु कीधी मुक्तानंद कहे मुक्ति मुक्तानंद कहे मुक्ति सुगम करी सीधी प्रभु जय सद्गुरु स्वामी जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी बोलो स्वामीनारायण भगवाननी। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।